श्रीमद् भगवत गीता मधुसूदन कृत संस्कृत भाष्यम प्रथम अध्याय 31वां श्लोक शुभारंभ। पुनरप्यास्थाना सामर्थ्य कारणमा निमित्तानि सूचकतया आसन्न दुःखस्य विपरीतानि वामनेत्र स्फुरणदिनी पश्यानि अनुभवामि अतोऽपि न वस्तुतं शक्नोमीत्यर्थम् अमना त्वा वित्तेन दुःखिता शोकनिबन्धन क्लेशमनो भवामि त्वत्तं सदानन्दरूपत्वो शोकसंसर्गिते कृष्णपदेन सूचितम् अतः सुजनादर्शने तुल्येऽपि शोकसंसर्गित्वा लक्षणविशेषत्वं माम शोकं कुर्वीत भाव केशवपदेन च तत्करणा सामर्थ्यं कुब्रह्मा सृष्टिकर्ता ईशो रुद्र समर्था तवात्यानुकम्पेतया गच्छेत्येते तद्योत्पत्ति भक्तदुःखकर्षित्वां कृष्णपदेनोक्तं केशवपदेन च केस्यादिदुष्टदैत्ये निबर्हणेन सर्वदा भक्तान् पालयसित्यो ममापि शोकनिवारेण पालयिष्यासि सूचित। एवं लिंगद्वारेण समीचीन प्रवृत्ते हेतु भूततत्त्वज्ञान प्रतिबंधकी भूत शोकं मुक्त्वा सम्प्रति तत्कारितां विपरीत प्रवृत्ते हेतु भूतां विपरीत बुद्धि दर्शयेति श्रेय पुरुषार्थ दृष्टमध्य दृष्ट्वां बहु विचारणादनु पश्चादपि न पश्यामि अशोचनामपि युद्धे हत्वा श्रियो न पश्यामि द्वाविमो पुरुषो लोके सूर्यमण्डलवेदिनौ परिब्रह्माण्डयोगयुक्तश्चरणे चाभिमुखोत इत्यादिना तैसेव श्रेयो विशेषाविधानते हन्तुस्तु न किञ्चित् सुकृतम् एवं स्वजनवदेऽपि श्रेयसोऽभावे स्वजनवदे सुतरां तदा भावयति ज्ञापयितुं स्वजनमित्युक्तम् ननु मावोद दृष्टं प्रयोजनं दृष्टप्रयोजनानि तु विजयो राज्यं सुखनिचं निर्विवाद नित्येताः पूर्वत्रं सुखं परत फलाकाङ्क्षा उपाय प्रवृत्तो कारणम् अतस्तदा काङ्क्षाया अभाव तदुपाये युद्धे भोजने इच्छा विरहीणैव पाकादौ मम प्रवृत्तिरनुपपन्यत्यर्थं कुतं पुनरीतितर पुरुषैरिष्यमाणेषु तवानिच्छेत्ये तथा त आह न च श्रेयोऽनुपश्यामि हत्वा स्वजनमावे न काङ्क्षे विजयं कृष्णं न च राज्यं सुखानि च किं नु राज्येन गोविन्दं किं भोगैर्जीवितेन वा यशामर्थे काङ्क्षितं नु राज्यं भोगसुखानि च तयैमे अवस्थितां युद्धे प्राणत्यागदा धनानि च किन्नैति भोगै सुखै जीवितेन जीवितसाधनेन विजयेनेत्यर्थ विना राज्यं भोगान् कौरव विजयेचं विनयनिवास तस्माकं तेनैव जगति श्लाघनीये जीवितानां किमेविकराङ्कितैरिति भावं गोशब्द
गोशब्दवाच्यानिन्द्रियाण्यादिष्टानतया नित्यं प्राप्तसत्त्वमेवं ममैक फलविरागं जानासीति सूचयन् सम्बोधयेति गोविन्देति राज्यादिनामक्षेपे हेतु सः यतेन स्वस्यं वैराग्येऽपि स्यानामर्थे यतनीये मित्ये पास्तम् एकाकिनो हि राज्याद्येनेऽपेक्षितमेद यथा यशातुं बन्धूनामर्थे तदेपेक्षितं तदेति प्राणान् प्राणासं धनानि धनासां च त्यक्ता युद्धे अवस्थिता इति स्वार्थं सीयार्थो वायं प्रयत्न इति भाव भोगशब्दं पूर्वत्रं सुखपरतया निर्दिष्टपेत्रं पृथसुखग्रहण सुखसाधनविषया पर प्राणधन शब्दो तदा सालाच्यकौ स्वप्राणत्यागेऽपि सुबन्धुनामुपभोगाय धनाशा सम्भवेदेति तद्धारणाय पृथग् धनग्रहणम् ईशामर्थे राज्यद्येपेक्षितं त्यत्रं नागत इत्याशङ्क्ये तान्निशिनस्ति स्पष्टं ननु यति कृपया त्वमेतान्नांसि तर्हि त्वामेति राज्यलोभेन हनिष्यन्त्येव अतस्तो मे वै तान्वात्वा राज्यं भुङ्क्षेतोतेताः त्रैलोक्यराज्यास्यापि येति तत्प्राप्त्यर्थमपि अस्मानं गणतोऽप्येतान्नं हन्तुमिच्छामि इच्छामपि न कुर्यामहं किं पुनर्न्यां मयि मात्रं प्राप्ते तु नान्यामिति किमु वक्तव्यमित्यर्थं मधुसूदनेति सम्बोधयेनं वैदिकमार्गप्रवर्तकत्वं भगवत सूचयति नान्येन्यानिन्याय धार्तराष्ट्र एव अन्तव्यास्ते सामत्येऽन्त क्रूर तत दुःख दातॄणां वधे प्रीति संभवयादित्येताः धार्तराष्ट्रान् दुर्योधनादीन् भ्रातृनियत्यं स्थिता नामास्वकं कां प्रीतिः स्यात् न कापीत्यर्थं न हि मूढजनोचितक्षिणा मात्रं वर्ति सुखा भासलोभेन चिरत नरकायातानुहेतु बन्धुवधोऽस्माकं युक्ता इति भावः जनार्दनेति सम्बोधनेन यदि बध्यायते तर्हि त्वमेवैतान् जयि प्रलये सर्वजनहिंसकेत्यपि सर्वपापा असंसर्गित्वादिति सूचयति ननु अग्निदोगरदश्चैवं शस्त्रपाणिर्धनापहं क्षेत्रतारहरश्चैवं षडेतिहातनयायन इति स्मृतिरेता संरेतासं च सर्वप्रकारैरातयित्वात् आतातायिनामायन्तं अन्या देवा विचारयन् नाततायि वदे दोषान्तुर्भवति कश्चन इति वचनेन दोषभाव प्रतीर्थे हन्तव्याय आचार्यं पितरं पुत्रास्तथैव च पितामह मातुला श्वशुरा पौत्रा श्याला सम्बन्धिनस्तथा यत्तान्नान्तुमिच्छामि गणतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतु किं नो मयि कृते
नियत्यदातराष्टानं का प्रतीश जनार्दन पापमेवाश्रयेदस्मान् हत्वैतान् ततायिन दुर्योधनादया आततायिन इत्याशङ्कया पापमेव वेति येतना ततायिनोऽपि त्वां स्थितन्नस्मानं पापमाश्रये देव तीश बन्ध अथवा पापमेवाश्रयेतं न किञ्चिदन्येत् दृष्टमदृष्ट्वा प्रयोजनमित्यर्थं न हिंसादितिं धर्मशास्त्रदाततायिनम् हन्यादित्यर्थं शास्त्रस्य दुर्बलत्वात् तदुक्तं यज्ञवल्क्येन स्मृत्यु विरोधे नान्यस्तु बलवान् व्यवहारत अर्थशास्त्रात् बलवर्धम शास्त्रमिति स्थिति अपरा व्याख्यानो ननु धार्तराष्ट्रान् घनतां भवतां पृथ्वीभावेऽपि युष्मान् घनतां धार्तराष्ट्राणां पृथिरस्येते वातस्ते युष्मानम् अन्योरित्येताः पापमेवेति अस्माकं मत्वा स्थितानि तान् ततायिनो धार्तराष्ट्रान् पूर्वमपि पापिनं सम्प्रतमपि पापमेवाश्रयितं मन्यते किञ्चित् सुखमित्यर्थं तथा चायुध्येतोऽस्मान् हत्वैतव पापिनो भविष्यति नास्माकं कापि चेति पापसम्बन्धादित्याभिप्राय फलभावादनार्थ संभवाच परहिंसा न कर्तव्येति न चं श्रेयनुपश्यामीत्यारभ्य उक्तम् तदोपं सरते अदृष्टफलभावानार्थं सम्भवश्च तशब्देन परामृश्यन्ते दृष्टसुखाभावामः स्वजनानहते माधवेति लक्ष्मीपति त्वान्ना लक्ष्मीके कर्मणि प्रवृत्तयितुमर्हसि इति भावम् कथं तर्हि परेषां कुलच्छे स्वजनाहिंसायाचं प्रवृत्तिस्तत्रः लोभोपहतबुद्धितो तेषां कुलक्षयादिनिमित्तदोषो प्रतिसन्धानभावात् प्रवृत्ति सम्भवतीत्यर्थम् अतएवं भीष्मादीनां शिष्टानां बन्धुवदे प्रवृत्त्यतो शिष्टाचारत्वेन वेदमूलत्वादितरे सामपि तत्प्रवृत्तिरुचित्यत्यपास्तं ये तु दर्शनात्यतिन्या यातं तत्र हि लोभादि ये तु दर्शने वेदमूलत्वं न कल्पयते इति स्थितापितं गद्यप्येति न पश्यन्ति तथापि कथमस्माभिः न गे मित्युत्तरश्लोकेन सम्बन्ध ननु यद्यप्येति लोभात् प्रवृत्तेस्तथापि आहुतेन निवर्तेत द्यूतादपि रणदपीति विजितं क्षत्रियस्यात्यादिदिवे क्षत्रियस्य युद्धधर्म युद्धार्जितं च धर्मे धनमितिं शास्त्रे निश्चयात् भवतां च तैराहुतत्वायुद्धे तस्मान्नारे वयं मन्तु धार्तराष्ट्रान् सुबान्धवान् स्वजनमिं कथं मत्वा सुखिनं स्याम माधव यद्यप्येति न पश्यन्ति लोभोपहतचेतस कुलच्छे कृतं दोषं मित्रद्वये च पातकम् कथं न ज्ञेयस्माभिः पापादस्मान् निवर्तितुं कुलच्छे कृतं दोषं प्रपश्याद्विजनार्दन कुलच्छे प्रणश्यन्ति कुलधर्म सनातना धर्मिनष्टे कुलं कृष्णम् अधर्मो अभिभवत्युत युद्धार्जितश्च धर्मिं धनमितिं शास्त्रं निश्चयात् भवतां च तैरा आहुत्वा युध्ये
प्रवृत्तिरुचितैवेति शङ्कयाः अस्मात् पाप बन्धो वद फलक युद्धरूपात् अयम् अर्थं श्रेय साधना ता ज्ञानायै प्रवर्तकं श्रेयश्च तद्देय श्रेयोनुबन्धन्ये अन्येथां सिनादीनामपि धर्मत्वापत्ते तथा चोक्तं फलतोऽपि च यत्कर्म नानार्थे नानुबन्धते केवलं प्रीतिहेतुत्वात् धर्मम् इति कथ्यते इति ततः शास्त्रे अनुबन्धिताया शास्त्र प्रतिपादितोऽपि स्नेहादावि भीष्माभिन्युद्येऽपि नास्माकं प्रवृत्तिरुचितेति एवं च विजयादिनामं श्रेयस्तेन नानाकाङ्क्षितत्वात् तदर्थं प्रवृत्तितव्यमिति दृढनियोतुमनार्थानुबन्धितेनाश्रये त्वमेव प्रपञ्चयान्ना सनातना परम्परा प्राप्ता कुलधर्मा कुलोचिता धर्मकुलच्छे प्रणश्यन्ति कर्तूरभावात् उतमपि अग्निहोत्राद्यानुष्ठानात्रिरु सनासीनं धर्म नष्टे जात्याभिप्राये कवचनम् अवशिष्टं बालादिरूपं कृष्णमपि कुलधर्मो भवति स्वाधीनतया व्याप्तोते उत शब्दं कृष्णपदेन सम्बन्धे अस्मिदैपतिभिः धर्ममतिक्रम्यं कुलच्छे कृतश्चेदस्माभिरपि व्यभिचारै कृते को दोष स्यादित्येव कुतर्कहता कुलस्त्रिय प्रदुष्येयोरे इत्यर्थम् अथवा कुलच्छेयकारी पतितपति सम्बन्धादेवं त्रिणां दुष्टत्वम् अशुद्धे सम्प्रति छेयि महापातकदूषित इत्यादि स्मृति कुलस्य शङ्करश्च कुलाग्नानां नरकायैवं भवतीत्यन्वय न केवलं कुलाग्नानामेव नरकपातः किन्तु तत्पितॄणामपीत्याह पतन्ति शब्दोप्यर्थं यतो वा पुत्रादीनां कर्तॄणामवावलुप्तां पिण्डोदकस्य च क्रिया येषां ते तथा कुलाग्नानां पितरं पतन्ति नरकयैवेत्यनुसंगे अधर्माभिवाद कृष्णं प्रदोष्यन्ति कुलस्त्रिय स्त्रीषु दुष्टासु पाष्णये जायते वर्णशङ्कर शङ्करो नरकायैवं कुलाग्नानां कुलस्य च पतन्ति पितरो येषां लुत्पिण्डोदकक्रिया दोषैरेति कुलाग्नानां वर्णशङ्करकारकै उष्णतेन्ति जातिधर्मा कुलधर्मात् शाश्वत उष्ण कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति न शुश्रुम अहो पद्मात् पापं कर्तुं व्यवसितां वयं यद्राज्यसुकुलोभेन हन्तु स्वजनमुद्यत जाति धर्मा क्षेत्रीयत्वादि निबन्धना कुलधर्मम् असाधारणस्य इति दोषैरुत्साद्यन्ते उत्सन्ना क्रियन्ते विनाशयन्त इत्यथ ततश्च प्रेतत्वपरावृत्ति कारणभावा नरक एव केवलं नितरां वासो भवति दुर्वमित्येनुश्रुमेत्याचार्यणां मुखद्वयं श्रुतवन्तो नं स्वाजोयेनं कल्पयामयेति पूर्वोक्तस्यैव दृढीकरणम् बन्धुवद पर्यवसाये युद्धाध्यायासायोऽपि सर्वथा पापिष्टतर किं पुनः युद्धम् इति वक्तुतो
तद्देव सायेनात्मानां शोचान्ना यदीदृशीति बुद्धि कुतं तर्हि युद्धाभिनिवेशागतो सोते न वक्तव्यम् अब्रिमिष्ये कारितयां मयोद्वात्यस्य कृतत्वादिति भाव। ननु तव वैराग्येऽपि भीमसेनादीनां युद्धोत्सुकत्वाद् बन्धुवधो भविष्येते त्वया पुनः किं विधेयमित्येताः प्राणादपि प्रकृष्टो धर्मं प्राणभित्या महिंसा पापा निष्पत्ति तस्मात् जीवनेपेक्षया मरणमेवं मम क्षमतरम् अत्यन्तये तवा ये भवेत् प्रियतरमिति पाठेऽपि स एवार्थम् अप्रतीकारं स्वप्राणत्राणाय व्यापारमकुर्वाणं बन्धुवधादेवसाय मात्रेणापि प्रायश्चिन्तान्तररहितं वा तथा च प्राणान्तप्रायश्चित्तेनैवं शुद्धिर्भविष्यति। यदि मां प्रतीकारं सहस्रं सहस्रपाणय धार्तराष्ट्रारणे अन्यो स्तन्मे क्षमतरं भवेत्। सञ्जय उवाच एवमुक्तार्जुनं संख्ये रथोपस्थुपावेशित विसृज्य सहस्रं चापं शोकसंविघ्नमानस। इति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्याय तृतीयर्थं ततं किं वृत्यमित्यपेक्षां संक्षये संग्रामे रथोपस्थे रथस्योपर्योपविशेषं पूर्वं युद्धार्थम् अवलोकनार्थं चोत्थितं सन शोकेन संविघ्न पीडितं मानसं यस्य। इति श्रीमत्परमहंस परिव्राजकाचार्य विशेश्वर सरस्वतीय पादशिष्यानो मधुसूदन सरस्वती विरचितायां श्रीमद्भगवद्गीता गूढार्थदीपिकायां प्रथमोऽध्याय। श्रीकृष्ण परमात्मने नमो नमः। श्रीकृष्ण परमात्मने नमो नमः।